ओम चत्वारि वाक् परिमिता पदानि तानि विदुर्ब्राह्मणाय मनीषिणः गुहात्रीणि निहितानेऽङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति अन्तरायतिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवम् तन्नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः शरणं करवाणि शर्मदन्ते चरणं वाणि चराचरोपजीव्यं करुणामसृणैः कटाक्षपातैः कुरु मामम्ब कृतार्थसार्थवाहम् आशासुराशी भवदङ्गवल्ली भासैव दासीकृतदुग्धसिन्धुम् मन्दस्मितैर्निन्दितशारदेन्दुं वन्दे रविन्दासनसुन्दरित्वाम् सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् नमो गङ्गाधरेन्द्राय शिष्यावनरताय च बुद्धिप्रदाय गुरवे ज्ञानरूपाय ते नमः। सर्वेभ्यः नमो नमः। अस्मिन् चम्पूरामायणस्य बालकाण्डस्य पठनवर्गे सर्वेषां भवतां स्वागतं व्याहरामि। प्रथमतः इदं वक्तुम् इच्छामि यत् अद्य विशेषदिनम् इति। कथम् इति चेत् शङ्करजयन्ती इति। वयं जानीमः आचार्याः अद्वैतसिद्धान्तप्रतिपादकाः शङ्कराचार्याः अस्मिन्नेव दिने जनिमवापुः इति। तथा च इतोपि विशेषः एकः वर्तते। अस्माकं परमेष्ठिगुरवः महामहोपाध्यायाः श्रीमन्तः रङ्गनाथशर्माणः तेषामपि जन्मदिनम् अद्य वर्तते इति। अतः अस्माभिः इदं दिनं सुष्ठु उपयुक्तम् इति मया भासते। एवञ्च प्रथमतः अतः शङ्कराचार्याणां तथा अस्माकं परमेष्ठिगुरूणां महामहोपाध्याय रङ्गनाथशर्मणाञ्च स्मरणं कृत्वा अग्रे सरामः इति वक्तुम् इच्छामि। वयं सर्वे जानीमः अस्माकम् आर्षपरम्परायां वेद एव सर्वविधनिःश्रेयससाधनीभूतो भवति। तदेव उक्तं वेद एव द्विजातीनां निःश्रेयसकरः परः इति। वेदः एव सर्वेषां द्विजातीनां निःश्रेयसकरः इत्युक्ते मोक्षसाधकः इति। अतः तादृशं वेदं वयं सर्वे पठितुं न शक्नुमः इति ज्ञात्वा पूर्वजैः ऋषितुल्यैः आचार्यैः ऋषिभिश्च नाना पुराणानि काव्यानि तथा च स्मृतिग्रन्थाः च रचिताः वर्वृतति। तत्र श्रीमद्वाल्मीकिरामायणम् आद्यम् इति कथ्यते। यतोहि तावत्पर्यन्तं वेदाः एव आसन्, छन्दोबद्धः संस्कृतश्लोकः नासीत्, किन्तु रामायणम् एव आद्यं छन्दोबद्धः श्लोकयुक्तः ग्रन्थः, आद्यः ग्रन्थः इति कथ्यते। तदेव उक्तं वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना इति। प्राचेतसात् वेदः साक्षात् रामायणरूपेण अवतारिता प्राचेतसा इति। एवम् अस्माभिः इदानीं रामायण ग्रन्थम् आधारीकृत्य
यः ग्रन्थरत्नः लिखितः श्रीमद्भोजराजेन तस्य अयं चम्पूरामायणम् इति ग्रन्थः पठितुम् इष्टः। अतः तत्पूर्वं काव्यानां परिचयं वयं प्राप्नुमः। यतोहि चम्पूरामायणम् एकं प्रसिद्धं काव्यं। काव्यं नाम किम् इति प्रथमतः अस्माभिः ज्ञातव्यं भवति। एवञ्च प्रथमतः काव्यानां परिचयः, तत्र काव्यविभागाः, अनन्तरं तत्र चम्पूविभागः, चम्पूविभागे चम्पूरामायणम्, अनन्तरं चम्पूरामायणस्य कर्तुः भोजराजस्य विवरणम्, अनन्तरं ध्यानश्लोकं वयं प्रविशामः। एकवारं राजीव महोदयः वदतु महोदय। स्क्रीन् शेरिंग करणीयम् आसीत्। क्षम्यताम्। क्रियताम्। दृश्यते वा सर्वैः? आं वर्य दृश्यते। अस्तु, काव्याध्ययनात् कस्यचित् कार्यस्य पूर्वम् अस्माभिः अनुबन्धचतुष्टयं ज्ञातव्यम् इति अस्माकं पूर्वजानाम् आशयः। कस्यचित् केषुचित् शास्त्रग्रन्थेषु अपि प्रथमं प्रयोजनं किं, तथा अधिकारी कः, विषयः कः, सम्बन्धः कः इति प्रथमम् उच्यते। महाभाष्येऽपि अथ शब्दानुशासनम् इति प्रारभ्य आचार्यैः पतञ्जलिभिः किमुक्तं, रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति व्याकरणशास्त्रस्यापि प्रयोजनम् उक्तम्। अतः अस्माभिः इदानीं चम्पूरामायणं पठ्यते। तस्य विषये अनुबन्धचतुष्टयं किम् इति वयमिदानीं जानीमः। प्रथमम् अधिकारी इति। अस्य ग्रन्थस्य पठने अधिकारी कः भवेत् इति। केषाञ्चित् ग्रन्थानां पठने अधिकारी एष एव भवेत् इति वर्तते। एवम् अधीतव्याकरणादिशास्त्रः, अनधीततर्कशास्त्रः, सः तर्कशास्त्रं पठितुमर्हति इत्यादि कुत्रचित् उच्यते। एवञ्च अत्र तु काव्याध्ययने जिज्ञासुः एव अधिकारी भवति इति। अस्माकं परमगुरुभिः सोती नागराजवर्यैः एवमुक्तं, किं, यः व्युत्पन्नः अस्ति, यः व्युत्पित्सुः अस्ति, तौ द्वावपि अधिकारिणौ इति उच्यते। व्युत्पन्नः किमर्थं काव्यं पठेत् इति चेत्, कस्मिंश्चित् शास्त्रे सः व्युत्पन्नः, तस्य शास्त्रस्य कुत्रचित् स्थानम् इति, उदाहरणं कुत्र इति चेत् काव्येषु भवेत् इति तेषाम् आशयः। अनन्तरं व्युत्पन्नः अपि व्युत्पित्सुः किमर्थं पठेत् इति चेत् भाषा कौशलवर्धनाय सः व्युत्पित्सुः अपि काव्याध्ययनं कर्तुम् अर्हः इति। अतः इदानीं वयं सर्वेपि व्युत्पित्सवः, इत्युक्ते व्युत्पत्तिं स्वीकर्तुम् इच्छवः। अतः वयं सर्वे अमुं ग्रन्थं पठितुं योग्याः अधिकारिणः इति वक्तुं शक्यते। अनन्तरं विषयः इति भवति। विषयः कः इति चेत् चम्पूरामायणस्य बालकाण्डम् एव अत्रत्य विषयः इति। अनन्तरं सम्बन्धः कः इति चेत् कस्यापि ग्रन्थस्य पठने सम्बन्धः अयमेव भवति, वाच्यवाचकभावः सम्बन्धः इति। वाच्यं
वाच्यः ग्रन्थरत्नः वाचकाः वयम् अतः वाच्यवाचकभावः सम्बन्धः ज्ञातव्यः वाच्यवाचकभावः सम्बन्धः अनन्तरं प्रयोजनं किम् काव्याध्ययनस्य प्रयोजनम् इदानीं चम्पूरामायणस्य बालकाण्डस्य अध्ययनस्य प्रयोजनं किम् प्रथमप्रयोजनं ज्ञानम् इति सामान्येन वयं वक्तुं शक्नुमः अनन्तरं काव्यप्रकाशे मम्मटाचार्यः काव्याध्ययनस्य प्रयोजनम् इति एवं वदति काव्यं यशसे अर्थकृते व्यवहारविदे शिवेतरक्षतये सद्यः परनिर्वृतये कान्तासंहिततया उपदेशयुजे इति काव्यं यशसे यशः प्राप्त्यर्थं यशसः प्राप्त्यर्थम् अनन्तरम् अर्थकृते धनप्राप्त्यर्थं पूर्वं कवयः किं कुर्वन्ति स्म काव्यं लिखित्वा राज्ञः समीपं गत्वा धनं प्राप्नुवन्ति स्म इति व्यवहारविदे काव्य अध्ययनेन क्षम्यताम् काव्य अध्ययनेन व्यवहारः संस्कृतव्यवहारः कथम् अस्ति कथं व्यवहारः करणीयः इति अस्माभिः ज्ञातुं शक्यते अतः व्यवहारविदे इत्यप्युक्तम् शिवेतरक्षतये शिवेतरं शिवं नाम भद्रं कल्याणं मङ्गलं शुभम् इत्यर्थः शिव इतर इत्युक्ते अशुभः अशुभस्य क्षतये नाशाय अशुभनाशाय अपि काव्याध्ययनं कर्तुं शक्यते अनन्तरं सद्यः परनिर्वृतये इत्युक्ते अस्माभिः इदानीम् अस्माकं परमा गतिः अस्ति मोक्षः तस्य मोक्षस्य प्राप्तिः अपि काव्येन भवति इति उच्यते कान्तासंहिततया उपदेशयुजे कान्तासंहिता इत्युक्ते पत्नी यथा पत्युः कृते वदति तथा काव्यं वदति इदानीं मन्दम् एवं करणीयमासीत् एवं न करणीयमासीत् इत्यादि काव्याध्ययनेन ज्ञायते अतः काव्याध्ययनस्य प्रयोजनानि एतानि अपि पूर्वजैः उक्तम् अनन्तरम् इदानीं काव्यं नाम किम् इति जिज्ञासा भवति काव्यं नाम किम् तत्र उच्यते वाक्यं रसात्मकं काव्यम् इति साहित्यदर्पणे विश्वनाथः वदति शब्दार्थौ सहितौ काव्यम् इत्यपि भामः वदति वाक्यं रसात्मकं वाक्यमेव काव्यम् अथवा शब्दार्थौ यत्र सहितौ वर्तेते तत् काव्यम् इति काव्यस्य द्वैविध्यं वर्तते दृश्यकाव्यं श्रव्यकाव्यम् साहित्यदर्पणे उक्तं दृश्यश्रव्यत्वभेदेन पुनः काव्यं द्विधा मतं दृश्यं तत्राभिनेयं तद्रूपारोपात्तुरूपकम् इति दृश्यकाव्यं श्रव्यकाव्यं दृश्यकाव्यम् इत्युक्ते नाटकादयः श्रव्यकाव्यम् इत्युक्ते श्रोतुं योग्यं श्रव्यं भवति तादृशानि काव्यानि इति तत्र श्रव्यकाव्ये भेदत्रयं वर्तते गद्यं पद्यं चम्पूः इति गद्यस्य उदाहरणं वयं जानीमः कादम्बरी बाणभट्टस्य इति पद्यं रघुवंशं कुमारसम्भवः इत्यादयः पद्यकाव्यस्य उदाहरणानि इत्यादीनि उदाहरणानि अनन्तरं चम्पूकाव्यस्य लक्षणं किम् इति जिज्ञासायां गद्यपद्यमयी काचित् चम्पूरित्यभिधीयते इति काव्यादर्शे उक्तं गद्यं पद्यं च यत्र विद्यते सा चम्पूः इति उच्यते गद्यपद्यमयं काव्यम् इत्यपि अस्ति गद्यपद्यमयं काव्यं चम्पूरित्यभिधीयते इति अस्तु चम्पूः इत्युक्ते किम् इति प्रश्नः भवति चम्पूः इत्युक्ते किम् चम्पयति सहैव गमयति प्रयोजयति गद्यपद्ये इति चम्पूः चपि गतौ इति धातुः गत्यर्थकाः सर्वेपि ज्ञानार्थकाः धातवः अपि भवन्ति इत्यस्ति अतः चम्पयति सहैव गमयति अवबोधयति अस्माकं कृते अर्थं
गद्यपद्ये सम्यक् अवबोधयति इति चम्पूः इति चम्पू शब्दस्य व्युत्पत्तिः औणादिकः ऊङ् प्रत्ययः इत्युक्तम्। अनन्तरं चम्पूकाव्यस्य महिमा नीलकण्ठविजयचम्पू इत्यत्र नीलकण्ठदीक्षितैः वर्णितं। संगः कस्य हि न स्वदेत मनसे माध्वीकमृद्वीकयोः इति। द्राक्षा अनन्तरं मधु एकत्र चषके स्थापयामः चेत् तत् खादामः चेत् यथा रुचिः भवति तथा चम्पूकाव्यस्य रुचिः भवति इति। यतोहि चम्पूकाव्ये गद्यमपि भवति पद्यमपि भवति। अतः उभयोः मेलनेन कथं रुचिः स्यात् इति तस्य अभिप्रायः। चम्पूरामायणे भोजः अपि वदति गद्यानुबन्ध रसमिश्रितपद्यसूक्तिर्हृद्या हि वाद्यकलया कलिते वगीतिः इति। गद्यानुबन्ध रसमिश्रितपद्यसूक्तिः गद्यैः गद्य शृङ्खलाभिः मिश्रितः पद्यसूक्तिः मिश्रिता पद्यसूक्तिः हृद्या भवति। कथम् इति चेत् वाद्यकलया कलिता गीतिः इव। वाद्यैः सहिता गीतिः इव। गीतम् इदानीं गीतं सामान्येन वदामः चेत् केवलं शृणुमः, किन्तु वाद्यं तबला मृदङ्ग इत्यादि वदामः तत्सर्वं भवति चेत् कथं तस्य रुचिः भवति। अतः गद्यानुबन्ध रसमिश्रितपद्यसूक्तिः हृद्या भवति इति भोजराजस्यापि अभिप्रायः। अनन्तरं चम्पूकाव्यानाम् इतिहासः इति। चम्पू इति काव्यप्रभेदस्य इतिहासः। चम्पू इति कुत्र दृष्टम् इति चेत् प्रथमतया ऐतरेयब्राह्मणे यजुर्वेदे च गद्यपद्यमयत्वं दृष्टमेव वर्तते। अनन्तरं पुराणेषु भागवतादिषु अपि गद्यपद्यात्मकत्वं दृश्यते एव। काव्येषु त्रिविक्रमभट्टस्य नलचम्पूः इति प्राचीनतमचम्पूकाव्यं वर्तते। त्रिविक्रमभट्टस्य नलचम्पूः इति। तथा च यशस्तिलकचम्पूः, भारतचम्पूः, विश्वगुणादर्शचम्पूः, चम्पूरामायणम् इत्यादिकं चम्पूकाव्यं वर्तते एव। इदानीं चम्पूरामायणस्य परिचयः इति। सामान्येन अहं वदन् अस्मि। चम्पूरामायणस्य परिचयः। चम्पूरामायणस्य कर्ता राजा भोजराजः। चम्पूरामायणस्य आधारग्रन्थः भवन्तः जानन्ति वाल्मीकिरामायणं। कालः 11 शताब्दः चम्पूरामायणस्य। शैली वैदर्भी इति उच्यते। वैदर्भी शैली अत्र विशेषः वर्तते। कालिदासस्यापि वैदर्भी शैली इति उच्यते। कथम् इति चेत् सामान्य दर्शनेन अपि अर्थः अवगम्यते इति। इत्युक्ते सुलभ काव्यं वैदर्भी शैली इत्युक्ते सुलभ शैली सा इति उच्यते। अनन्तरं काण्डानि चम्पूरामायणे रामायणे 7 काण्डानि सन्ति, किन्तु चम्पूरामायणे 6 काण्डान्येव सन्ति। 7 इति लिखितं तन्न। तत्र 5 काण्डानि एव भोजेन लिखितानि। 5 काण्डानि भोजेन लिखितानि। बाल अयोध्या अरण्य किष्किन्धा सुन्दर युद्ध इति 5 काण्डान्येव। सुन्दरकाण्डपर्यन्तं भोजराजेन लिखितं। युद्धकाण्डं लक्ष्मणसूरिकविना लिखितं। लक्ष्मणसूरिः इति सः अपि भोजराजशैल्या एव लिखितवान्, सम्यक् लिखितवान् युद्धकाण्डम्। अनन्तरं चम्पूकाव्यस्य विशेषणं, चम्पूरामायणस्य विशेषणं किम् इति चेत् तत्र भोजराजः किं कृतवान् इति चेत् वाल्मीकेः गौरवार्थम् अथवा यथा वाल्मीकिरामायणं तथा मयापि लिखितम् इति अभिमानेन वा भोजेन रामायणस्यैव प्रथमश्लोकः साक्षात् अत्र चम्पूरामायणे प्रस्तुतः। रामायणस्य प्रथमश्लोकः
कः इति चेत् मानिषाद प्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकम् अवधीः काममोहितम्। रामायणस्य प्रथमश्लोकः यतो हि तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम् इत्यस्ति, किन्तु रामायणस्य आरम्भः कुत्र भवति इति चेत् मानिषाद प्रतिष्ठां त्वम् इत्यनेन श्लोकेन एव भवति। अतः स एव श्लोकः, साक्षात् स एव श्लोकः चम्पूरामायणे भोजेन अपि अत्र उल्लिखितः। अनन्तरं प्रतिकाण्डमपि प्रथमश्लोकस्य प्रथमपदं वाल्मीकिरामायणे यदस्ति तदेव अत्रापि चम्पूरामायणे लिखितम्। अयोध्याकाण्डे अथ इति वाल्मीकिरामायणे अस्ति, अत्रापि अथ इत्येव अस्ति इति। एवञ्च भोजराजेन वाल्मीकेः गौरवप्रदर्शनं कृतम् इत्युक्ते वाल्मीकिं प्रति गौरवप्रदर्शनं कृतम्, अथवा वाल्मीकिना यथा रामायणं लिखितं तथापि तथा एव किञ्चिदपि अविहाय मया लिखितम् इति एतेन ज्ञातुं वयं शक्नुमः। अनन्तरं भोज चम्पू इति यत् काव्यमस्ति चम्पूरामायणमिति, तस्य व्याख्यानानि बहूनि सन्ति। अत्र अस्माभिः तु रामचन्द्रबुधेन्द्रविरचितं व्याख्यानम् आद्रियते। अस्मिन् वर्गे पाठभागे रामचन्द्रबुधेन्द्रविरचितं व्याख्यानम् आद्रियते। अस्तु, कर्तुः परिचयः इति। चम्पूरामायणस्य कर्ता भोजराजः, तस्य राज्यं भवति विदर्भः। विदर्भराज्यं राजधानी भवति धारानगरम्। तस्य कालः 11 शतकमेव। नामान्तराणि अपि सन्ति। भोजदेवः, राजा भोजः, धारेश्वरः। भोजः नैकेषु शास्त्रेषु निपुणः आसीत्। पाण्डित्यं भोजस्य नैकेषु शास्त्रेषु आसीत्। तस्य ग्रन्थरत्नानि दृष्ट्वा वयं जानीमः। ग्रन्थरत्नं दृष्ट्वा कृतयः, सरस्वतीकण्ठाभरणं, शृङ्गारप्रकाशः इति अलङ्कारशास्त्रे रचितवान्। अनन्तरं चम्पूरामायणम् इति काव्यं रचितवान्। शब्दानुशासनम् इति व्याकरणशास्त्रस्यापि ग्रन्थं लिखितवान्। संगीतप्रकाशः इति संगीतशास्त्रे लिखितवान्। समराङ्गणसूत्रधारः इति वास्तुशास्त्रेपि ग्रन्थं लिखितवान्। रघुवंशस्य व्याख्यानमपि भोजराजः कृतवान् इति। तत्र भोजस्य चरितं बल्लाळः इति कविना भोजप्रबन्धे लिखितं वर्तते। तत् सत्यं वा न वा इति अन्यो विचारः, किन्तु तत्र भोजस्य कनिष्ठपिता मुञ्जः आसीत्। सः राज्यलोभात् एनं हन्तुम् आज्ञाम् अदात्। राज्यलोभात् भोजं हन्तुम् आज्ञाम् अदात्, किन्तु भोजेन एकः श्लोकः उक्तः। कः इति चेत् मान्धाता च महीपतिः कृतयुगालङ्कारभूतो गतः सेतुर्येन महोदधौ विरचितः क्वासौ दशास्यान्तकः अन्ये चापि युधिष्ठिरप्रभृतयो याता दिवं भूपते नैकेनापि समङ्गता वसुमती मुञ्जत्वया यास्यति इति। मान्धाता च महीपतिः कृतयुगालङ्कारभूतः। मान्धातः अपि दिवं गतवान्। अनन्तरं सेतुर्येन महोदधौ विरचितः रामः अपि दिवं गतवान्। अनन्तरं अन्ये चापि युधिष्ठिरप्रभृतयो याता दिवं भूपते। युधिष्ठिरप्रभृतयः अपि दिवं गताः, किन्तु एकेन अपि वा साकं, एकेनापि वा सह वसुमती भूमिः न गता। प्रायः मुञ्ज, हे मुञ्ज, भवतः साकं वसुमती गच्छेत् इति भोजः वदति। तस्य आशयः भवतः आशा एवम् अस्ति इति, किन्तु मरणसमये भवान् किमपि न नयति भवान् इति।
इदम् अमुं श्लोकं श्रुत्वा भोजराजं पुनः आनीय मुञ्जः राज्ये स्थापयति। अनन्तरं तथा च कालिदास बाण भवभूति माघादयः सर्वे कवयः एतस्यैव धारेश्वरस्य भोजराजस्य आस्थानम् अलमकार्षुः इति तत्र बल्लाळकविना व्यलेखि, किन्तु तदसत्यम् इति इतिहासकाराः विद्वांसः अपि वदन्ति। एवञ्च काव्य कर्तृ परिचयं कृत्वा इदानीं साक्षात् ध्यान श्लोकं प्रविशामः। लक्ष्मीं तनोतु नितरामितरानपेक्षम् अंघ्रिद्वयं निगमशाखिशिखा प्रवालम् हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नम् विघ्नाद्रिभेदशतधारधुरन्धरन्नः। पुनः वदामि। लक्ष्मीं तनोतु नितरामितरानपेक्षम् अंघ्रिद्वयं निगमशाखिशिखा प्रवालम् हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नम् विघ्नाद्रिभेदशतधारधुरन्धरन्नः। अयं चम्पूरामायणस्य आद्यश्लोकः तथा च ध्यानश्लोकश्च। अस्माकं पूर्वजैः सर्वैः अपि एषा परम्परा कृता कस्यापि कार्यस्य आरम्भे भगवतः ध्यानं करणीयम् इति। मंगलादीनि मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते इति महाभाष्ये उक्तम्। मंगलादीनि मंगलमध्यानि, आदौ मंगलं क्रियते, मध्येपि मंगलं क्रियते, अन्तेपि मंगलं क्रियते। एषा अस्माकं भारतीयानां परम्परा। तां परम्पराम् अविहाय भोजराजः अपि स्वग्रन्थे चम्पूरामायणे मंगलं प्रथमम् आचरति। लक्ष्मीं तनोतु नितराम् इति श्लोकेन। तत्र प्रथमम् अस्माभिः काव्य पठन परंपरा एवं वर्तते। पदच्छेदः, पदार्थोक्तिः, विग्रहो, वाक्ययोजना, संशयस्य समाधानं, व्याख्यानं पंचधा स्मृतम् इति। व्याख्यानं कथं करणीयम् इति चेत् पंचधा करणीयम् इति उच्यते। कथं? पदच्छेदः, पदार्थोक्तिः, विग्रहः, पदच्छेदः पदानां छेदः, पद्यस्थ पदानां छेदः, अनन्तरं पदार्थोक्तिः, पदार्थानाम् इत्युक्ते तत्र विद्यमान पदानाम् अर्थस्य उक्तिः, वदनम् इति, अर्थकथनम् इत्यर्थः। पदार्थोक्तिः। विग्रहः इत्युक्ते तत्र विद्यमान समासानां समस्तपदानां विग्रहः। वाक्ययोजना इत्युक्ते अन्वयः, तेषां पदानाम् अन्वयः। विग्रहो वाक्ययोजना। संशयस्य समाधानम्, अन्ते संशयानां समाधानं, श्रोतॄणां संशयानां समाधानम् इति काव्याध्ययन परंपरा वर्तते। तामेव परंपरां वयम् अत्रापि अनुसरेम। तत्र पदच्छेदः कथम् इति चेत् लक्ष्मीं तनोतु नितराम् इतरानपेक्षम् अंघ्रिद्वयं निगमशाखिशिखा प्रवालम्
हैरम्बम् अम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरं नः इति पदच्छेदः। लक्ष्मीं तनोतु नितराम् इतरानपेक्षम् अंघ्रिद्वयं निगमशाखिशिखाप्रवालम् हैरम्बम् अम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरं नः इति पदच्छेदः। पदार्थोक्तिः तेषां पदानाम् अर्थः कः इति। लक्ष्मी, लक्ष्मीर्नाम संपत्, ऐश्वर्यं, धनं। तां लक्ष्मीं तनोतु, करोतु, संपादयतु, विस्तारयतु, विदधातु। लक्ष्मीं संपदं विस्तारयतु। कथं विस्तारयतु इति चेत् निश्चयेन। कथं, पुनः कथं? इतरानपेक्षम्, अन्येषाम् अपेक्षा यस्य नास्ति तादृशम् अंघ्रिद्वयम्। अंघ्रिः नाम पादः इति। पदंघ्रिश्चरणोस्त्रियाम् इति अमरः। अंघ्रिः, अंघ्रिद्वयम्, पादद्वयम् इत्यर्थः। निगमशाखिशिखाप्रवालम्, निगमः वेदः इत्यर्थः। निगमः वेदः, निगमः एव शाखी, शाखाः अस्य सन्ति इति शाखी। शाखाः अस्य सन्ति। शाखा इत्युक्ते वृक्षस्य शाखाः एव। शाखाः अस्य सन्ति इति शाखी भवति। तत्र अमरः वृक्षो महीरुह शाखी विटपी पादपस्तरुः इत्यमरः। निगमशाखी, वेदः एव वृक्षः। इदानीं भवतां कल्पना भवेत्, वेदः, वेदः अस्ति, संपूर्ण वेदराशिः, सा एव वृक्षरूपेण अस्ति। निगमः एव शाखी रूपेण अस्ति। निगमशाखी शिखा, तस्य वृक्षस्य शिखा इत्युक्ते अग्रभागः। तस्य वृक्षस्य शिखा अग्रभागः। तादृश अग्रभागे विद्यमानं प्रवालं, नवपल्लवं, चिगुरु इति वदामः कर्णाटकभाषायां। प्रवालमङ्कुरोऽप्यस्त्री इत्यमरः। प्रवालः, प्रवालम्, अंकुरः, नवाङ्कुरः। इदानीं वसन्तकाले वृक्षाणां नवाङ्कुरः यद्भवति तदेव प्रवालम् इति पदेन कथ्यते। इदानीं निगमः वेदः, निगमशाखी, निगमः एव शाखी, निगमः एव वृक्षः, वेदः एव वृक्षः। तादृश वृक्षस्य शिखा अग्रभागः, वृक्षस्य अन्ते अग्रभागः, अग्रभागे विद्यमानं नवपल्लवं। प्रवालम् इत्युक्ते पल्लवं, नवपल्लवम् इति। इदानीं सः गणेशस्य पदद्वयं वर्णयन् अस्ति। विनायकं स्तौति, तत्र विनायकस्य पदद्वयं कथम् अस्ति इति वर्णयन् अस्ति। विनायकस्य पदद्वयं कथम् अस्ति इति चेत् निगमशाखिशिखा प्रवालम् इति। निगमवृक्षस्य अग्रभागे यत् पल्लवं वर्तते तादृशम् इत्युक्ते निगमः वेदः, वेदः एव वृक्षः, तस्य अग्रभागः, वेदवृक्षस्य अग्रभागः कः भवितुमर्हति? वेदानाम् अन्ते किमस्ति इति चेत् उपनिषदः।
वेदान्तः उपनिषदः सन्ति। निगमशाखिनः शिखा इत्युक्ते उपनिषदः, शिखायाः प्रवालम् उपनिषदः यत् सारं वर्तते तदेव अंघ्रिद्वयं, गणपतेः अंघ्रिद्वयं तदेव इत्युक्ते गणपतिः वेदांत प्रतिपाद्यः, गणपतेः अंघ्रिद्वयं वेदांत प्रतिपाद्यं वर्तते, उपनिषत् प्रतिपाद्यं वर्तते इति। हैरम्बम् इति, हैरम्बम्, हेरम्बः इत्युक्ते विनायकः इत्यर्थः। हेरम्बः विनायकः, गणेशः, विघ्नराजः। सः तस्य इदम् इति प्रत्ययः, हैरम्बम् हेरम्बस्य इदं विनायकस्य इत्यर्थः, विनायकस्य पदद्वयम् इत्यर्थः। अम्बुरुह डम्बर चौर्य निघ्नम्, अम्बुरुह, हरि ओम्, अम्बुरुहः कमलम्, अम्बुनि रोहति इति अम्बुरुहः कमलम्, कमलस्य डम्बरं, कमलस्य डम्बरः इति व्यत्यासः जातः। डम्बरो स्त्री संरम्भः, आडम्बरो स्त्री संरम्भः इति अमरशेषे वर्तते। डम्बरः इत्युक्ते सौन्दर्यम् इत्यर्थः। अम्बुरुहः कमलः, कमलम्, कमलस्य सौन्दर्यम्, कमलस्य सौन्दर्यम्, डम्बरम्, डम्बरः इत्युक्ते। तस्य चौर्यम्, कमलस्य सौन्दर्यं यदस्ति तस्य चौर्यं, तस्य अपहरणे, तस्य चौर्ये इत्युक्ते कमलस्य सौन्दर्यं यदस्ति तस्य चौर्ये निघ्नम्, तस्य चौर्ये रतम्, कमलस्य सौन्दर्य चौर्ये रतम्, अंघ्रिद्वयं, गणपतेः अंघ्रिद्वयं, गणपतिः, गणपतेः अंघ्रिद्वयं तादृशं सुन्दरमस्ति, कमलस्य सौन्दर्यमपि अपहरति, कमलवत् सुन्दरं गणेशस्य अंघ्रिद्वयम् इत्यर्थः। अनन्तरं विघ्नाद्रिभेद शतधार धुरन्धरम्, विघ्नाः, विघ्नोऽन्तरायः प्रत्यूहः इति अमरः। विघ्नाः इत्युक्ते अंतरायाः, आपदः, आपत्, कष्टगळु इत्यर्थः। तादृशाः विघ्नाः कथं सन्ति इति चेत् पर्वतरूपेण सन्ति। विघ्नाः महत् पर्वतरूपेण, तादृश विघ्नपर्वतानां भेदः, तादृश विघ्नपर्वतानां भेदः, विदारणं, छेदनं, तादृश विघ्नपर्वतानां छेदने शतधार धुरन्धरम्, शतधारः इत्युक्ते इन्द्रस्य वज्रायुधम्, इन्द्रस्य हस्ते आयुधं भवति, तस्य शतधारः वज्रायुधम् इति नाम वर्तते। इन्द्रस्य वज्रायुधं यथा पर्वतानां भेदने इत्युक्ते सर्वेषां राक्षसानां भेदने धुरन्धरम् अस्ति। शतधारः इन्द्रस्य वज्रायुधं यथा राक्षसानां भेदने, छेदने, खण्डने धुरन्धरं, पुरतः धुरं वहति, धुरं धरति इति धुरन्धरम्, अग्रे तिष्ठति इत्यर्थः। अग्रे इदानीं राक्षसाः युद्धार्थम् आगताः चेत् इन्द्रस्य वज्रायुधम् एव गत्वा अग्रे तिष्ठति, इन्द्रः एव प्रथमं युद्धं करोति, वज्रायुधं सर्वान् नाशयति। अतः तादृश वज्रायुधवत् विघ्नः, विघ्नरूप अद्रीणां भेदने गणेशस्य अंघ्रिद्वयम् अस्ति इत्यर्थः। विघ्नाः एव अद्रयः, विघ्नाः एव पर्वताः,
तादृशानां पर्वतानां भेदने छेदने विदारणे शतधारवत् धुरन्धरं शतधारः वज्रायुधं यथा शक्तः अस्ति तथा एव विघ्नपर्वतानां भेदने गणेशस्य अंघ्रिद्वयं शक्तः शक्तम् इत्यर्थः। नः इत्युक्ते अस्माकम् अस्मत् शब्दस्य षष्ठी विभक्ति बहुवचनस्य रूपम् अस्माकम् अस्माकं लक्ष्मीं तनोतु इति अग्रे एतत् सर्वं सम्यक् ज्ञायते। इदानीं समस्तपदानां विग्रहः यथा पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना संशयस्य समाधानम् इत्यस्ति तथैव गच्छन्नस्मि। अनन्तरं चतुर्थभागे इत्युक्ते विग्रहो वाक्ययोजना इत्यत्र भवतां कृते स्पष्टं ज्ञायते अस्य श्लोकस्य अर्थः कः इति। इतरानपेक्षम् इति समस्तपदम् एकमस्ति। विग्रहः कथम् इति चेत् न विद्यते अपेक्षा यस्य तत् न विद्यते अपेक्षा अन्येषाम् अपेक्षा न विद्यते यस्य इति अनपेक्षम् न विद्यते अपेक्षा यस्य। इदानीं विघ्नाद्रि भेदने विघ्नभेदने तथा च लक्ष्मीदाने लक्ष्म्याः दानेपि गणेशस्य अन्यस्य देवस्य आश्रयः नापेक्षितः। इदानीं शिवः ददातु अनन्तरं विष्णुः ददातु इति अपेक्षा नास्ति। गणेशः एव यदपेक्षितं तत् सर्वं दातुं शक्तः। स एव अर्थः अत्र उक्तः इतरेषाम् अनपेक्षम् अंघ्रिद्वयम् अन्येषाम् अपेक्षा एव नास्ति। वयं गणेशं नुमः चेत् सः एव सर्वं दातुं शक्तः अन्येषाम् अपेक्षा नास्त्येव गणेशस्य इत्यर्थः। अनन्तरम् अंघ्रिद्वयम् द्वौ अवयवौ अस्य इति द्वयम् अंघ्रियोः द्वयम् इदानीं पादद्वयम् इति अंघ्रियोः द्वयम् अंघ्रिद्वयम् इति षष्ठी तत्पुरुष समासः। निगमशाखिशिखा प्रबालम् इत्यस्य विग्रहः कथम्। निगमः एव शाखी निगमः वेदः वेदः एव शाखी वेदः एव वृक्षः निगमशाखी निगमशाखिनः शिखा वेद वृक्षस्य शिखा अग्रभाग निगमशाखिनः शिखा निगमशाखि शिखा तादृश निगमशाखि शिखायाः प्रवालम् अन्ते विद्यमानम् अंकुरं नवपल्लवम् निगमशाखि शिखायाः अन्ते विद्यमानं नवपल्लवम् निगमशाखि शिखा प्रवालम्। अंबुरुह डंबर चौर्य निघ्नम् अंबुरुहः अंबुरुहस्य डंबरः अंबुरुहः कमलं तस्य डंबरः सौन्दर्यं तादृश अंबुरुह डंबरस्य चौर्ये अपहरणे निघ्नम् आयत्तम् अधीनो निघ्न आयत्तः इति अमरः तस्य अंबुरुह डंबरस्य चौर्यम् अंबुरुह डंबर चौर्यम् तादृश अंबुरुह डंबर चौर्ये निघ्नम् सप्तमी समासः तत्पुरुष समासः अंबुरुह डंबर चौर्ये निघ्नम् अंबुरुह डंबर चौर्ये रतम् इति कमलस्य सौन्दर्य अपहरणे रतम् इत्यर्थः। अनन्तरं विघ्नाद्रिभेद शतधार धुरन्धरम् विघ्नाः एव अद्रयः विघ्नाद्रयः विघ्नपर्वताः इति अन्तराय पर्वताः इति पर्वतरूपेण सन्ति विघ्नाः। अनन्तरं तादृशानां विघ्नाद्रीणां भेदः विघ्नाद्रीणां छेदः भङ्गः तेषां विदारणं
तादृश विघ्नाद्रिभेदानां विघ्नाद्रिभेदे शतधार इव धुरन्धरम् शतधारः यथा राक्षसानां छेदने अग्रे भवति इत्युक्ते समर्थः अस्ति तादृशं विघ्नाद्रिभेद शतधार धुरन्धरं गणेशस्य अंघ्रिद्वयम् इत्यर्थः। अधुना पश्यामः अन्वयः पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना वाक्ययोजना इति। वाक्ययोजना इत्यत्र विभागद्वयम् इत्युक्ते भेदद्वयम् अस्ति। यथा खण्डान्वयः दण्डान्वयः इति। खण्डान्वयः इत्युक्ते आकाङ्क्षापद्धतिः इत्यपि वयं वक्तुं शक्नुमः। एकं क्रियापदं प्रथमं चिनुमः श्लोके विद्यमानम्, अनन्तरं तस्य यद्यद् अपेक्षितं तत्सर्वम् अनुमिनुमः अथवा अन्विषामः। सा आकाङ्क्षापद्धतिः इति उच्यते। आकाङ्क्षापद्धत्या एवं तनोतु इति क्रियापदम्। लक्ष्मीं तनोतु नितरामितरानपेक्षम् इत्यत्र तनोतु इति क्रियापदम्। किं तनोतु? किं तनोतु? लक्ष्मीं तनोतु, लक्ष्मीं तनोतु, संपदं तनोतु, ऐश्वर्यं तनोतु, ऐश्वर्यं तनोतु। अनन्तरं कथं तनोतु इति चेत् नितरां तनोतु, निश्चयेन तनोतु, निश्चयेन लक्ष्मीं तनोतु इति। अनन्तरं केषां तनोतु इति चेत् नः अस्माकं कृते लक्ष्मीं तनोतु। लक्ष्मीं कः तनोतु? किम् अथवा अत्र किम् इति प्रश्नः कर्तव्यः। लक्ष्मीं किं तनोतु इत्युक्ते अंघ्रिद्वयं तनोतु, अंघ्रिद्वयं तनोतु। पुनः प्रश्नः कस्य अंघ्रिद्वयम् इति चेत् हैरम्बम् अंघ्रिद्वयम्, विनायकस्य अंघ्रिद्वयम्। इदानीं पश्यन्तु कस्य अंघ्रिद्वयम्? किं तनोतु? अंघ्रिद्वयं तनोतु। कस्य अंघ्रिद्वयं? हैरम्बम् अंघ्रिद्वयं तनोतु। हैरम्बम् अंघ्रिद्वयं किं तनोतु? हैरम्बम् अंघ्रिद्वयं लक्ष्मीं तनोतु। हैरम्बम् अंघ्रिद्वयं लक्ष्मीं कथं तनोतु? हैरम्बम् अंघ्रिद्वयं लक्ष्मीं नितरां निश्चयेन तनोतु, विस्तारयतु, ददातु इति अर्थः। अनन्तरं कीदृशम् अंघ्रिद्वयम् इति। अंघ्रिद्वयस्य विशेषणम् इदं। कीदृशम् अंघ्रिद्वयम्? इतरानपेक्षम् अंघ्रिद्वयम्। इतरेषाम् अपेक्षा यस्य अंघ्रिद्वयस्य नास्ति। इदानीम् अन्यस्य अपेक्षा नास्ति, गणेशस्य अंघ्रिद्वयम् एव सर्वं दातुं शक्तम् इत्यर्थः। इतरानपेक्षम् अंघ्रिद्वयम् लक्ष्मीं तनोतु। अनन्तरं पुनः कीदृशम् अंघ्रिद्वयम् इति चेत् निगमशाखिशिखाप्रवालम्। निगमः वेदवृक्षस्य अन्तभागे विद्यमान प्रवालसदृशम् इत्युक्ते वेदान्तप्रतिपाद्यम् हैरम्बम् अंघ्रिद्वयम् अस्माकं नितरां लक्ष्मीं तनोतु इत्यर्थः। पुनः कीदृशम् अंघ्रिद्वयम् इति चेत् अंबुरुह डंबर चौर्य निघ्नम्। अंबुरुहः कमलं, तस्य डंबरः सौन्दर्यं, तस्य डंबरस्य चौर्यम् इत्युक्ते अपहरणं, तस्मिन् निघ्नं, तस्य अंबुरुह डंबर चौर्ये निघ्नं, कमलस्य सौन्दर्य अपहरणे रतम् इति। इत्युक्ते कमलवत् सुन्दरम् अंघ्रिद्वयम्, पादद्वयम्, गणेशस्य पादद्वयम् अस्माकं लक्ष्मीं तनोतु। पुनः कीदृशम् अंघ्रिद्वयम् इति चेत् विघ्नाद्रिभेद शतधार धुरन्धरम्। विघ्नाः एव पर्वतरूपाः,
तादृशानां विघ्नानां भेदे इत्युक्ते विदारणे छेदने शतधार धुरन्धरं शतधारः वज्रायुधं सः यथा अग्रे तिष्ठति समर्थः तथा समर्थम् अंघ्रिद्वयम् विनायकस्य अंघ्रिद्वयम् अस्माकं लक्ष्मीं तनोतु। वस्तुतः कथम् अन्वयं करणीयम् इति चेत् इतरानपेक्षम् अंघ्रिद्वयं तनोतु। कः तनोतु? अंघ्रिद्वयं तनोतु। किं तनोतु? लक्ष्मीं तनोतु। अंघ्रिद्वयं हैरंबं अंघ्रिद्वयं लक्ष्मीं तनोतु इति। अनन्तरं पुनः प्रश्ने हैरंबं अंघ्रिद्वयं कथं लक्ष्मीं तनोतु? हैरंबं अंघ्रिद्वयं नितरां लक्ष्मीं तनोतु। पुनः हैरंबं अंघ्रिद्वयं केषां लक्ष्मीं तनोतु? हैरंबं अंघ्रिद्वयं नः अस्माकं लक्ष्मीं तनोतु। अनन्तरं हैरंबं अंघ्रिद्वयं कीदृशं हैरंबं अंघ्रिद्वयं अस्माकं नितरां लक्ष्मीं तनोतु इति चेत् इतरानपेक्षं हैरंबं अंघ्रिद्वयं अस्माकं नितरां लक्ष्मीं तनोतु। पुनः कीदृशं अंघ्रिद्वयं लक्ष्मीं तनोतु इति चेत् निगमशाखिशिखाप्रवालम् इतरानपेक्षं हैरंबं अंघ्रिद्वयं नः नितरां लक्ष्मीं तनोतु इति संपूर्णवाक्यैः अस्माभिः अन्वयः कर्तव्यः। एवमेव अग्रेपि। अनन्तरं खण्डान्वयः जातः, इदानीं दण्डान्वयः इत्युच्यते। कथम् इति चेत् अनेन भवद्भिः सम्यक् ज्ञातुं शक्यते यथा इतरानपेक्षं निगमशाखिशिखाप्रवालम् अम्बुरुहडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधारधुरन्धरं हैरंबं अंघ्रिद्वयं नः नितरां लक्ष्मीं तनोतु इति अस्य श्लोकस्य अर्थः वर्णयितुं शक्यः। कथं पुनः वदामि। इतरानपेक्षम् अन्येषाम् अपेक्षा यस्य नास्ति, ब्रह्म विष्णु शिवादीनाम् अपेक्षा नास्ति, अन्येषां देवानाम् अपेक्षा नास्ति, गणेशः एकः एव सर्वं दातुं शक्नोति इत्यर्थः। इतरानपेक्षं गणेशस्य अंघ्रिद्वयमेव सर्वं दातुं शक्नोति। इतरानपेक्षं निगमशाखिशिखाप्रवालम् इत्युक्ते निगमः वेदः, शाखी वेदरूपी वृक्षः, वेदरूपी वृक्षस्य शिखा अग्रभागः उपनिषदः, तस्य प्रवालम् उपनिषदः यत्सारं वर्तते तदेव अंघ्रिद्वयम् इत्युक्ते गणेशस्य अंघ्रिद्वयं वेदान्तप्रतिपाद्यम् इत्यर्थः। अनन्तरम् अम्बुरुहडम्बरचौर्यनिघ्नं कमलस्य सौन्दर्यस्य चौर्ये अपहरणे निघ्नं कमलवत् सुन्दरं गणेशस्य अंघ्रिद्वयम्। अनन्तरं विघ्नाद्रिभेदशतधारधुरन्धरं विघ्नाः एव अद्रयः पर्वताः, विघ्नरूपी पर्वताः, तेषां छेदने इत्युक्ते तेषां नाशने शतधारधुरन्धरं शतधार इव समर्थं हैरंबं हेरंबस्य इदं गणेशस्य इदं गणेशस्य अंघ्रिद्वयं पादयुगलं गणेशस्य पादयुगलं नः अस्माकं नितरां लक्ष्मीं तनोतु। निश्चयेन लक्ष्मीं संपादयतु, लक्ष्मीं तनोतु इति अर्थः। इदानीं पदच्छेदः, पदार्थोक्तिः, विग्रहः, वाक्ययोजना, संशयस्य समाधान। विग्रहः वाक्ययोजना इति चतुर्धा श्लोकस्य व्याख्यानं समाप्तम्। कोऽपि प्रश्नः अस्ति वा? नावगतम् इति किमपि?
महोदयः एकः प्रश्नः अस्ति। नः इत्युक्ते शब्दः न शब्दः षष्ठी विभक्ति बहुवचनं वा? न न, अस्मत् अस्मत् शब्दस्य षष्ठी विभक्ति बहुवचनम्। अहम् आवां वयं मां मा आवां नौ अस्मान् नः मया आवाभ्याम् अस्माभिः मह्यं मे आवाभ्यां नौ अस्मभ्यं नः मत् आवाभ्याम् अस्मत् मम मे आवयोः नौ अस्माकं नः मयि आवयोः अस्मासु इति। अत्र मम मे आवयोः नौ अस्माकं नः इति। अत्र षष्ठी विभक्ति बहुवचनम्। अस्तु अस्तु महोदय, धन्यवादः। श्लोकः सम्यक् अवगतः वा? आं सम्यक् अवगतं महोदय। कोऽपि प्रश्नः पुनः? प्रश्नः? अस्तु, अग्रे गच्छामः वा? आं वर्याः। अस्तु, इदानीम् अस्य श्लोकस्य तात्पर्यार्थः इति इदमपि वक्तव्यमासीत्। विनायकस्य अंघ्रिद्वयम् आशीर्दाने अन्येषाम् अपेक्षा यस्य नास्ति तादृशम् उपनिषत् प्रतिपाद्यं कमलस्य सौन्दर्यापहरणे रतम् इत्युक्ते कमलवत् सौन्दर्ययुतं विघ्नपर्वतानां ध्वंसने वज्रायुधवत् समर्थं पादयुगलम् अस्माकं कृते निश्चयेन लक्ष्मीं तनोतु इति अस्य तात्पर्यार्थः। विनायकस्य गणेशस्य आशीर्दाने अन्येषाम् अपेक्षा यस्य नास्ति तादृशम् इत्युक्ते तत्र शब्दः कः अस्ति? इतरानपेक्षम् इति। आशीर्दाने अन्येषां देवानाम् अपेक्षा यस्य नास्ति इतरानपेक्षम् अंघ्रिद्वयम् गणेशस्य पादयुगलम् निगमशाखिशिखाप्रवालम् इत्यस्य उपनिषत् प्रतिपाद्यम्। निगमः वेदः, वेदः एव शाखी वृक्षः, वेदवृक्षस्य शिखा अन्तभागः उपनिषत्, तस्य प्रवालम् इत्युक्ते तस्य अंकुरम् इत्युक्ते तस्य सारः, उपनिषत् सारः, उपनिषत् प्रतिपाद्यम् गणेशस्य अंघ्रिद्वयम् इत्यर्थः। अनन्तरं विघ्नाद्रिभेद शतधार धुरन्धरम्, विघ्नाः एव अद्रयः, पर्वताः विघ्नपर्वताः। भवतां मनसि एवं चित्रम् आगच्छेत्, विघ्नाः एव पर्वतरूपेण अग्रे सन्ति, तस्य भेदनं गणेशस्य पादद्वयम् एव करोति। कथम् इति चेत् शतधार धुरन्धरम्, शतधारः इत्युक्ते वज्रायुधः यथा राक्षसानां छेदने अग्रे भवति तथा विघ्नध्वंसने गणेशपादद्वयम् अग्रे एव सर्वदा भवति। गणेशपादद्वयं सर्वसमर्थं विद्यते इत्यर्थः इति। अत्र दशवादनं जातम्, इतोपि 10 निमेषं स्वीकरोमि, अस्तु वा? अस्तु अस्तु। अस्य श्लोकस्य भावार्थः इत्युक्ते विशेषार्थाः केचन सन्ति, तान् उक्त्वा उपसंजिहीर्षामि। विशेषार्थः लक्ष्मीं तनोतु इत्यत्र कः विशेषार्थः इति चेत् भोजराजः चम्पूरामायणं लिखन् अस्ति, सत्यं खलु? भोजराजः चम्पूरामायणं लिखन् अस्ति। सः झारेश्वरः, सः राजा वर्तते, तस्य सम्पदः अपेक्षा अस्ति वा? लक्ष्मीं तनोतु इति गणेशपादयुगलं स्तौति सः। लक्ष्मीं भोजराजः लक्ष्मीम् अपेक्षेत वा इति कस्यचित् मनसि शङ्का उदेत। शङ्का उदेति चेत् तदा
एके विद्वांसः तत्र उत्तरं वदन्ति तथा नास्ति भोजराजः साक्षात् धारेश्वरः सः ऐश्वर्यवान् एव किन्तु अत्र लक्ष्मीं तनोतु इत्यस्य आशयः कः इति चेत् वाग्लक्ष्मीं तनोतु अर्थलक्ष्मीं तनोतु वागर्थलक्ष्मीं तनोतु इति अत्र अर्थः इति इत्युक्ते सम्पदं तनोतु अंघ्रिद्वयम् इति भोजराजस्य आशयः नास्ति। इदानीं कार्यं किं चम्पूरामायणस्य रचनं तत्र का लक्ष्मीः अपेक्षिता इति चेत् वाग्लक्ष्मीः अपेक्षिता अर्थलक्ष्मीः अपेक्षिता। कालिदासेन यथा रघुवंशे उक्तं वागर्थाविव सम्पृक्तौ इति वागर्थौ एव अत्र प्रधानौ स्तः। अतः वागर्थयोः अपेक्षा अस्ति भोजराजस्य। अतः वाग्लक्ष्मीं तनोतु अर्थलक्ष्मीं तनोतु इति भोजराजस्य आशयः स्यात् इति एके विद्वांसः अवदन्। अनन्तरम् इतरानपेक्षम् इति अत्रापि कश्चन विशेषः वर्तते। इतरानपेक्षम् इत्यत्र तत्र व्याख्याकारेण अपि लिखितमस्ति। इतरानपेक्षम् इति अस्माभिः इदानीं पदद्वयम् इत्यस्य अंघ्रिद्वयम् इत्यस्य विशेषणम् इति स्वीकृतम्। इत्युक्ते अन्येषां देवानां केषामपि सहायता नापेक्षिता। गणेशस्य पादयुगलमेव तादृशं समर्थं वर्तते इति। अत्र इतरानपेक्षम् इति क्रियाविशेषणम् इत्यपि वयं स्वीकर्तुं शक्नुमः इति व्याख्याकारः वदति। कथम् इति चेत् इतरेषाम् अनपेक्षम् इतरानपेक्षम् इति पूर्वं कृतम् अस्माभिः। इतरैः अनपेक्षम् इत्यपि अस्माभिः व्याख्यानं कर्तुं शक्यते। तस्य कः अर्थः भवेत् इत्युक्ते क्रियाविशेषणं भवति चेत् कः अर्थः भवेत् इति चेत् इतरैः अनपेक्षम्। इतरः अन्यः कोऽपि वदति मम धनं ददातु, मम कार्यानं ददातु, मम गणकयन्त्रं ददातु, मम दूरवाणीं ददातु इति तेन अपेक्षा कृता। किन्तु तेन अपेक्षितुं न शक्यत एव। किमपि विशिष्टं तदपेक्षया उन्नतं किमपि अस्माकं कृते ददातु। इतरानपेक्षं तेन अपेक्षितुमेव यन्न शक्यम्, अन्येन यद् अपेक्षितुमेव न शक्यं तादृशं मम कृते ददातु इति क्रियाविशेषणम् अपि इतरानपेक्षम् इति शब्दं प्रयोक्तुं शक्नुमः इति कवेः आशयः इति। अत्र एकः श्लोकः चिन्तितः इदानीमेव मनसि आगतः। कवीनाम् आशयं वयं ज्ञातुं न शक्नुमः। अपारे काव्यसंसारे कविरेकः प्रजापतिः इति उच्यते। काव्यसंसारे कविः एव प्रजापतिः। सः यथा सृष्टवान् अस्माभिः तथा दर्शनीयं तावदेव। अतः कवीनाम् आशयः कथं भवेत् इति केचन व्याख्याकाराः तत्र व्याख्यानं कुर्वन्ति। तथापि अस्माभिः अन्तः गत्वा दृश्यते चेत् एतादृश विशेषार्थाः अपि ज्ञातुं शक्याः इति अस्माभिः अवधेयम्। अस्तु, समयः जातः। कोऽपि प्रश्नः? एकक्षणं प्रश्नः अत्र कोऽपि नास्ति। केवलम् अभिनन्दनात्मकं किञ्चन पद्यं। वाणी गणेशस्य हि भोजवाणीं व्याख्यातुमर्ह गुणकोटिगर्भ स्वर्गस्थितस्यात् भुवमेव भोजः पश्यन् प्रतुष्यन् मुदमाप्यनन्देत् इत्यस्ति। आहत्य अत्यन्तं सुन्दर्या शैल्या देववाण्या भोजराजस्य चम्पूरामायणं व्याख्यायते। अद्य प्रथमसत्रम् अभिनन्दनानि। वाणी गणेशस्य श्रीगणेशस्य वाणी भोजवाणीं व्याख्यातुम् अर्ह। बहवः वाग्गुणाः तद्वाण्यां सन्ति। अर्ह सा वाणी गुणकोटिगर्भ। एवं स्वर्गस्थितस्यात् भुवमेव भोजः।
स्वर्गे भोजराजः उपविश्य भुवमेव पश्यन् प्रतुष्यन् मुदं सन्तोषम् आप्य नन्देत् समृद्धिम् आप्यात् इति अत्र अभिप्रायः। अभिनन्दनानि। प्रथमसत्रं नूतनप्रकारस्य प्रकल्पस्य च अभिनन्दनानि। अग्रे च अभिवृद्धिः भवतु इति कामये। धन्यवादः धन्यवादः। उमामहेश्वरयोः सुपुत्रः इव श्रीगणेशः। अरे राम न किमपि। उमामहेश्वरयोः इति उक्तम्। अस्तु, कोऽपि प्रश्नः अस्ति वा? इतोपि अर्थान् अवगतः इति चेत् पुनः वदामि अहम्। सम्यक् आसीत् गुरुवर्य, धन्यवादः। बहु सम्यक् आचार्य, धन्यवादः। धन्यवादः धन्यवादः।